नाम्नी सुप्रिया सूर्यवंशोद्भवस्य राजेशुक्तनादेशस्य सागरिका नाम अस्माकं मम सह कुटुम्बानां क्षेम स्थैर्य वीर्य विजय अभय आयुः आरोग्य ऐश्वर्य अभिवृद्ध्यर्थं धर्म अर्थ काम मोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थं मम गृहे व्यापारे उद्योगे अष्टलक्ष्मी स्थिरनिवास योग्यता सिद्ध्यर्थं मम मंडल दीक्षा अंतर्गत हरिहरपुत्र अय्यप्प स्वामी संपूर्ण अनुग्रह प्रसाद सिद्ध्यर्थं निर्विघ्नता शबरी यात्रा योग्यता सिद्ध्यर्थं अन्योन्य ब्राह्मण गुरु सहाय द्वारा मणिकंठ स्वामी अष्टोत्तर शतनाम परिपूजनम अहम करिष्ये गणेशाम्बिकाय महाजायामि दानं समर्पयामि आवाहयामि आसनं समर्पयामि कलशंलो पूतोटि नीळु चल्लंడి पादयोगा शर्करामद संयुक्तं स्नानार्थं प्रदिक्ष्यतां पंचामृतेन स्नापयामि पंचामृत स्नानान्तरेण पुनरपि शुद्धोरके स्नापयामि आपो इष्टामयो वः स्थानबोध्येदातना महेर्णायोगशिवतमोसः मलनीर्जल तस्य बादेनामस्ते नो माद्रा तस्माद्रङ्गमाम्बो यस्य क्षामिदापो जनताजनः वस्त्रोपवस्त्रार्थे कार्पासमर्पयामि गन्धं परिकल्पयामि गन्धं रूपेण पशुमावे गन्धद्वारा ईश्वरे सर्वभूतानां स्वामी होपोपविशेष्यं गंधं परिकल्पयामि आर्द्रकाचूर्णं समर्पयामि कुंकुमविलेपनं समर्पयामि परिमलद्रव्याणि परिकल्पयामि पूजास्ते ऋतुकालोद्भव सौभाग्य द्रव्याणि मंगलमहनीराजनदीपं चन्द्रयामि हिरण्यपात्रं मधुपूर्णं ददाति मधुव्योथानीति एकदा ब्रह्मणोपहस्ते गदेवैजमानायुष्टे ददाति आनन्दनीराजनं परिकल्पयामि नीराजनान्तेन सुधात्मनि कुर्यामि नेत्रे प्रशान्तायामि नमस्करोमि एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् दिव्यमंत्र पुष्पांजलिं समर्पयामि चेतुरक्षित गणपति गौरी प्रसादं यजमानस्य शिरसा गृह्णातु उत्तरे शुभकर्मणे अनिर्विघ्न गौरी प्रसादं यजमानस्य शिरसा गृह्णातु अखण्डित सौभाग्यवती भव निदास्थानं प्रवेशयेषु शुभां तस्मि विषयेण देवहितं यथायो तस्य इन्द्रो तस्य वाः तस्य पूषा विश्ववेदाः तस्य नस्तारिश्वरिश्वरेणि तस्य नो बृहस्पतिर्ददातु ॐ शान्तिः ॐ नमस्ते गणपतये तमेव कक्षं दत्तमसे तमेव केवलं दत्तासि तमेव केवलं भक्तासि तमेव सर्वं कलविदं ब्रह्मासि तं साक्षादात्मासि नित्यं कुशं वच्मि सत्यं वच्मि पंचामृतं भूमिरासोनदोनिलोका तं चत्वारि वाक्पदानि तं गुणत्रयातीतः तमोसात्रयातीतः तं देहत्रयातीतः तं कालत्रयातीतः तं मूलाधारासोसृत्यं तं शक्तित्रयात्मकः तां योगिनो ज्ञायन्ति नित्यं तं ब्रह्मास्त्र अनुस्वारपरतरः अर्थेन्द्रहृदौ कालेन रुद्धौ एतदोनस्वरूपौ गकारपूर्वरूपौ अकारोद्यमरूपम् अनुस्वारशान्तिरूपं तन्नोर्निप्रचोदयात् एकरक्तचित्रहस्तं पादकं गृहीतानौ उतञ्जवरब्रह्मस्य विभ्राणं मोषकर्तजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवासौ रक्तगन्धायुक्ताङ्गं रक्तपुष्पैः सम्पूर्णं भक्त्याङ्गं पिनन्ते जगद्गानमस्तौ आविर्भूतदृश्यारूपे विचारणम् एतद्याय शिवनित्यं च योगी योगिनामरः नमो प्रातपदये नमो गणपतये नमः प्रवरपदये नमस्ते अस्वलम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमः परिणीर्याफलापुष्पाय पुष्पिणे बृहस्पतिप्रसूतास्तानं चत्वरमसः फलं मनोरथफलं पुत्रपौत्रप्रवर्धनं यस्मात् तस्मात् क्षेत्रफलोदकेन स्थापयामि या परिणीर्याफलापुष्पाय पुष्पिणे बृहस्पतिप्रसूतास्तानं चत्वरमसः फलं मनोरथफलं पुत्रपौत्रप्रवर्धनं यस्मात् तस्मात् शिवं यस्यात्मशान्तिं प्रयच्छ मे फलोदकेन स्थापयामि फलोदकस्नानान्तरेण पुनर्विशुद्धोदकेन स्थापयामि आपो
आपोषामयोगः सामूर्तेर्दातना महेरणाक्षते योगशुद्धमोषा तस्सभादेदेहनः उक्तेरु मात्रा तस्माद्रङ्गमाम्भो यस्य क्षयायिन्वरापो जनेथा जनः महागणाधिपतये नमः गन्धं परिकल्पयामि कुङ्कुमविलेपनं समर्पयामि परिमलद्रव्याणि परिकल्पयामि पूजार्थे ऋतुकालोद्भव ఒక పువ్వు పెట్టి దండం పెట్టు పుష్పం పరికల్పయామి అనయా కూడా మహాగణాధిపతేన భగవాన్ సర్వాత్కా సర్వం శ్రీ విఘ్నహర్తార మహాగణపతి దేవత సుప్రియత సుప్రసన్నా వరదా భవతు ఆ పువ్వు తీసుకొని కళ్ళకలుకొని పక్కకు పెట్టే ఉత్తర చండీశ్వరాయ నమః महागणपतिर्मागणपतिर्सूयेतु आपोष्टामयोगवः स्थानभूर्जयदातना महेरणाक्षते योगशुभतमोरसा तस्सभादेदेनावस्तेरु मात्रा तस्मादरङ्गमावो यस्य क्षया इव रापोजनेथा जनः शुचियं धृत्वा शुद्धोरकेन स्तपयामि आपोष्टामयोगवः स्थानभूर्जयदातना महेरणाक्षते योगशुभतमोरसा तस्सभादेदेनः वस्तेरु मात्रा तीसुक्षसे विग्रहं तीसुक्षसे ఇప్పుడు తాంబాణం ఎక్కడ పెట్టావు స్వామి అంటే ఈనే ఉంటది దాంట్లో ఉంటది గంధద్వారాశ్వరేశ్వరీం సర్వభూతానాం స్వామిహోపహేస్యం గంధం పరికల్పయామి అద్రకాచూర్ణం సమర్పయామి కుంకుమలేపనం సమర్పయామి పరిమళద్రవ్యాణి పరికల్పయామి యజ్ఞోపవీతం పరమం పవిత్రం ప్రజాపతేయసాయం పురస్కార్ ఆయుష్యమగ్రియం పదమం చ శుభ్రం యజ్ఞోపవీతం పరమస్తు తేజః योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवते चन्द्रमा वापां पुष्पमो वाचस्राय मातां निर्यामि अभ्यवक्राय नावलं कुर्यामि वसन्ताग्राय मासन्दो कुर्यामि अग्नेन्द्रेण मानेत्रं कुर्यामि वसूर्पगणाय माकरणं कुर्यामि ओं वासन्ताय मालानं कुर्यामि ओं गणाधिपाय माश्रं कुर्यामि ओं सर्वेश्वराय नमः सर्वाण्यङ्गानि पूजयामि गणपतये नमः ओं गौरीपुत्राय नमः ओं गणेश्वराय नमः ओं चन्द्राय नमः ओं अव्ययाय नमः ओं भूताय नमः ओं दक्षाय नमः ओं अध्यक्षाय नमः ओं निजन्द्रियाय नमः ओं मंगलवाते नमः ओं नन्दसेवराय नमः ओं वाणीप्रदाय नमः ओं अव्ययाय नमः ओं सर्वसिद्धिप्रदायकाय नमः ओं सर्वत्रयाय नमः ओं शार्वीर्याय नमः ओं सर्वात्मकाय नमः ओं सृष्टिकर्ते नमः ओं देवाय नमः ओं अनेकात्माय नमः ओं शिवाय नमः ओं शुद्धाय नमः ओं मुख्यक्षत्राय नमः ओं लंबोदराय नमः ओं सूर्पगणाय नमः ओं हरये नमः ओं ब्रह्मविन्द्रमाय नमः ओं कालाय नमः ओं ग्रहवणे नमः ओं कामने नमः ओं सौरसूर्याग्नोषाय नमः ओं पाशाकुराय नमः ओं चण्डाय नमः ओं गुणागिराय नमः ओं निरञ्जनाय नमः ओं मकरवशाय नमः ओं सर्वसिद्धाय नमः सिद्धार्थरामयाय नमः ओं वीरव्रताय नमः ओं वरदाय नमः ओं शाश्वताय नमः ओं रुद्रे नमः ओं निजप्रियाय नमः वीरवयाय नमः ओं रत्ने नमः ओं चक्रे नमः ओं शाब्दे नमः श्रीराय नमः हरयाय नमः पुरगाराय नमः श्रीवते नमः उदयाक्षराय नमः पुराणवेदे नमः कृताय नमः हरिकल्पशानाय नमः रत्नचौडामणे नमः कान्ताय नमः आपादाय नमः अमायाय नमः अश्वश्रीगाय नमः सौम्याय नमः भक्तिवादायकाय नमः शान्ताय नमः एवंताय नमः स्थानरुद्राय नमः ज्ञान्ये नमः जयाताय नमः दाताय नमः देवविजयाय नमः प्रवेवरागमाय नमः श्रीकण्ठाय नमः सुरेश्वराय नमः रामास्त्राय नमः विदेय नमः नागादिकोविदे नमः सूरकण्ठाय नमः वेङ्कटे नमः सामूहिकाय नमः तस्मै नमः गुरुसुताय नमः अग्रण्ये नमः वीराय नमः वागीकाय नमः इंद्रायकाय नमः गुरुविलुप्याय नमः अग्रमूर्ते नमः अद्भुतमूर्ते नमः आमेराय नमः रामचन्द्राय नमः ब्रह्मवल्लभाय नमः वत्सराय नमः माये नमः मुसवानाय नमः कृष्णाय नमः कृष्णाय नमः प्रसन्नात्मे नमः सर्वसिद्धिप्रदायकाय नमः सिद्धिबुद्धिसमेत श्रीमन्महागणाधिपतये नमः दोषपूर्णेश्वराय वन्दे नानाविधपरिवर्तनपुष्पाणि परिकल्पयामि पुष्पस्योपरि धूपम् वनस्पतिरूपे नानाविधे समजो आग्नेय सर्वदेवानां धूपोऽयं दृश्यते अभिदधीपं दर्शयामि धूपदीपाग्रेणां ततः फलनैवेद्यं
सत्यं कर्तेर्वजन्यामि ओंकाराय स्वाहा उपानाय स्वाहा ज्ञानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा ब्रह्मणि आत्मां प्राय नैवेद्य निवेदयामि मध्ये मध्ये उदकपाणिं समर्पयामि पूर्वापोषं समर्पयामि उत्तरापोषं समर्पयामि हस्तं प्रक्षालयामि हिरण्यपात्रं मधुरपूर्णं ददाति दिव्यो सानीति एकदा ब्रह्मणो भक्ते करेव यजमानाय स्नेहदाति मंगलार्कविदास्यासेयाते लक्ष्मीरासस्यां वेदयामा परिपालय मानवमुखेयालयोगां शम्भुर्नागेश्यामा परिपालय नीराजनान्त्रेण शुद्धात्मै तोयामि नेत्रेषु रक्षां दारयामि नमस्करोमि एकदन्ताय मुनेर्वृन्दाय धीमहि तन्नो दन्तिः प्रचोदयात् कन्यमो नमः गणपति भगवाने आदिमो नमः गणपति भगवाने सर्वैयप्प महागणाधिपतये नमः यथास्थानं प्रवेशयेत् महागणाधिपतये नमः यथास्थानं प्रवेशयेत् योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्त्रः तस्कर्माणेभ्यः ऊर्ध्वन्निगाद्वेषजं षण्णोऽस्तद्विपदे षष्ठपुष्पदे ॐ शान्तिः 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 सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपाद सपोमिं विश्वदोदुस्वाहा इंद्रदिशद्दशांगुलं पिंडी పెట్టిరు దాని వల్ల నాదే రామస్మయమారోజాయాం చతుషా పాదోస్య విశ్వభూతాని నివాస్యాం దివి త్రిపాదోద్భవదే పురుషः పాదోస్య హావాత్రా తతో విశ్వం చక్రాపదోషాసనాశనేయే తులసే దేవాని మదన సంతోష్య సీనాతే త్రిశ్వైశ్వర్తవిః సప్తాస్యాస ప్రదయః సప్తస్వరకదా देवायज्ञन्तर्वानामवत्तं पुरुषं पदं सम्यक्तं परिप्रोक्षणो प्रणयात्मकदा तेन देवाय यथा साक्षात् शेषे तस्मात् ज्ञानसर्वतः संवृतं पुरुषदाभ्यं अशोचाच्चदेवायुज्ञानान्यासे तस्मात् ज्ञानसर्वतः बाहुकाउरुपादा उच्यते ब्राह्मणो सर्वमासे बाहुरादिकपुरः उरुदस्य द्वैषः पद्गां क्षोत्रोर्धायः चन्द्रवामनसोजाता सूर्योर्धायः मुखान्तश्चाकृष्ट प्राणात् वायुजायः नाभ्यारासीन्तरिक्षं श्रीश्वस्तु समर्तदा अध्यां पूर्वदिशस्तोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेनं पुरुषं महन्तं मारुत्यवर्णं तमसुकुमारे सर्वाणि रूपाणि विच्चरीरः नामानि रूपान् पुरन्दरास्ते दाता प्रसाद्यमुदारहारा चक्रं विद्वामेश्वरस्य तमेव विद्वान् देवोतिनाशपन्थाः अयनाय विद्यते यज्ञेन यज्ञमयन्तदेवाः तान् धर्मान् परमाज्ञातन तेनाकं महिमा सृजन्ते सुखभोगप्रवर्धनस्मात् तस्मात् श्रोण्यस्य शान्तिं स्वयस्य मे परोरमे स्थापयामि परोरमस्नानान्तरेण शुद्धोरमे स्थापयामि आत्मैष्ठामि योगः तालुभूचेद्राक्षरेयो शुद्धमोसा तस्वादेनां श्रीरुमात्रा तस्मात् रङ्गमाम्बोयस्य ख्यानदा आम्बोधने दादनः अनया प्रजापतिनेन भगवान् सर्वात्मका सरस्वती वल्ली देवसेनधरे सुब्रह्मण्येश्वर स्वामी देवता सुप्रियता सुप्रसन्ना वरदा आम्बोयिष्ठामि योगः साधुचेद्राक्षरामहेरणाक्षते योगसुखमोदा तस्वादेनां श्रीरुमात्रा तस्मात् रङ्गमाम्बो यस्य ख्यानदा आम्बोधने दादनः పంతులు शुद्धोरकेन स्थापयामि కొంచెం మీరు ఆపుతారా మీకోసం యాది పూజ పడతలేదు మీ మాట లెక్క పడుతున్నాయి వీడియో మీరు అందరు లేవు నా కోసం ఈడున్నాయి కదా ఇది ఒకటి కడిగి చిన్నది అవసరం లేదు బయటికి తెల్ల పూలు దాంట్లో వేసి అదే కడిగినాక ఇది అవి పూలు పండ్లదే కదా స్వామి దాంట్లో పూలు వేసి పూల తెల్ల పూలు వేసేసి ఆ బేసిన్ మనోహరం విలేపనం చేతులకు పాదాలకు అట్లాగే విభూతి కూడా పెట్టి కొంచెం విలేపనం సురశ్రేష్ట ప్రీత్యర్థంబర సిద్ధి శ్రీమన్మహావాయిద ఇది అటు స్వామి 20 లేకుంటే మామూలుగా రిఫైండ్ ఆయిల్ పోసినా బాధలేదు కింది కూడా గంధం పరికల్పయామి కుంకుమ విలేపనం పరికల్పయామి కుంకుమం కాంచనా దివ్యం కామనా కామసంభవా కుంకుమేన చిరాదేవ గృహాణ శ్రీమన్మహా షణ్ముఖాయ నమః
समर्पयामि यज्ञोपवीतं परमं पवित्रं प्रजापते यस्सहयं पुरस्तात् आयुष्यमप्रियं प्रथमं च शुक्रं यज्ञोपवीतं बलमस्तु तेजः योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति पुष्पमालिकान् परिकल्पयामि शङ्खाय नमः ओम वाल्मीकि भवाय महाकालो पूजयामि इंद्रावसैनिकाय महाजामे पूजयामि ओम बुद्धाय महादेवे पूजयामि ओम दैनाथाय महाभूत पूजयामि ओम बालकवटकाय नमः पूजयामि ओम कटकाराय नमः नाम पूजयामि सर्वाभिषदाय नमः देव पूजयामि ओम जारवक्षस्त्रे नमः वक्षस्त्रं पूजयामि नेत्रदायकाय नमः बाहुं पूजयामि रजतन्याय नमः खण्डं पूजयामि प्रभुराय नमः दुर्गं पूजयामि पुरुषश्रेष्ठाय नमः नासिकां पूजयामि पुण्यमूर्ते नमः सर्वं पूजयामि कमलोचनाय नमः लोचां पूजयामि कस्तूरीन्द्रगात्राय नमः पूजयामि वेदविजय नमः प्रथमं पूजयामि तिलोकवेदमहाक्षरं पूजयामि भस्मोद्धूलितविग्रहाय नमः सर्वाण्यङ्गानि पूजयामि शिववाहनाय नमः द्विजगुराय नमः द्विषट्नेत्राय नमः शक्तिधराय नमः विष्टाप्रबन्धनाय नमः तारकासुमार्गे नमः रक्षोरबन्धाय नमः भवत्ताय नमः ओम प्रमत्ताय नमः ओम मत्ताय नमः सुरसेनसुराध्यक्षाय नमः देवसेनाम्ने नमः ओम प्राज्ञाय नमः कृपालवे नमः ओम भक्तवत्सलाय नमः ओम वासुदाय नमः ओम शक्तिधराय नमः ओम कुमाराय नमः रौद्राय नमः ओम सेनान्ये नमः ओम जर्मणे नमः ओम विशाखाय नमः ओम शंकराचार्याय नमः ओम सुरस्वामे नमः ओम गणस्वामे नमः ओम सर्वस्वामे नमः ओम सनातनाय नमः ओम अनन्तशक्ते नमः ओम अक्षोभ्याय नमः ओम भारतीयंतराय नमः ओम गंगासुराय नमः ओम सर्वभूताय नमः ओम आहुताय नमः ओम कावगात्र्याय नमः ओम ब्रह्माय नमः ओम ब्रह्माय नमः ओम ब्रह्माय नमः ओम कमलासनोस्ताय नमः ओम एकवर्णाय नमः ओम द्विवर्णाय नमः ओम त्रिवर्णाय नमः ओम सुवर्णवर्णाय नमः ओम चतुर्वर्णाय नमः ओम पंचवर्णाय नमः ओम प्रजापतये नमः ओम महापतये नमः ओम अग्निगर्भाय नमः ओम शमीगर्भाय नमः ओम विश्वेशे नमः ओम सुरालिंगाय नमः ओम हंसनाय नमः ओम स्वगराय नमः ओम पटवे नमः ओम पटवेशपुरे नमः ओम पुष्णे नमः ओम गवस्ते नमः ओम गहनाय नमः ओम चंद्रवर्णाय नमः ओम कलाधराय नमः ओम मायाधराय नमः ओम महामाये नमः ओम कैवल्याय नमः ओम शंकराचार्याय नमः ओम विष्णुयोने नमः ओम अनेयात्मने नमः देववते नमः ओम अनामयाय नमः ओम परमेश्वरे नमः ओम परब्रह्मणे नमः ओम वेदगर्भाय नमः ओम विरासुताय नमः ओम पुरन्दरगण्यावते नमः ओम महासारस्वताय नमः ओम शिखाहस्राविलापे नमः ओम रोगनाय नमः ओम रोगनाथाय नमः अनन्तमूर्ते नमः ओम आनन्दाय नमः ओम सुगण्डीकवेदाय नमः ओम दक्षाय नमः ओम परब्रह्माय नमः ओम महारब्बाय नमः ओम जागृते नमः ओम कारणोपाध्याय नमः ओम कानाद्यव्याय नमः ओम ईश्वराय नमः ओम राय नमः ओम प्राणाय नमः प्राणाय प्राणाय नमः विद्यान्ते नमः वेदकाय नमः श्यामलाय नमः सुब्रह्मण्याय नमः गुहाय नमः वीराय नमः ब्रह्मण्याय नमः ब्राह्मणप्रियाय नमः वंशबुद्धिकराय नमः वेदवेद्याय नमः अक्षयफलप्रदाय नमः ओम वल्ली देवसेन समेत सुब्रह्मण्येश्वर स्वामी देवताभ्यो नमः नानाविधपरिमलपत्रपुष्पाणि परिकल्पयामि बाबासाहेब ఇగో సామి చక్రవేది గురుసామి ఫోటోలా లేదు ఇగో షుగర్ ఇచ్చి స్వామి आत्मने नमः सत्यं वर्तेन परिहञ्चामि अमृतमस्तु अमृतो वस्त्रमसि स्वाहा ओम प्राणाय स्वाहा उपानाय स्वाहा ज्ञानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा ब्रह्मणात्मा स्वाहा नैवेद्यं निवेदयामि मध्ये मध्ये उदकपाणिं समर्पयामि पूर्वापोषं समर्पयामि उत्तरापोषं समर्पयामि हस्तं प्रक्षालयामि मुखं प्रक्षालयामि पादौ प्रक्षालयामि चन्दनं समर्पयामि मङ्गलमहनीराजनदीपं सन्दर्शयामि हिरण्यपात्रं मदोर्पूर्णं ददाति मृग्योषानीति एकदा ब्रह्मणोपहर्ते गदे वेदवानास्ते दोदाति आनन्दनीराजनं परिकल्पयामि नीराजनान्तरेण शुद्ध आत्मनीं समर्पयामि लीलास्वामिवारि नेत्रे सुरक्षान्दारयामि नमस्करोमि तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुखप्रचोदयात् वल्ली देवसेन समेत सुब्रह्मण्येश्वर स्वामी देवताभ्यो नमः प्रार्थना पूर्वक नमस्कारान् समर्पयामि नमस्करोमि अनयाक्तावाय सपरिवार देवता पूजनेन भगवान् सर्वात्मकासुरं श्री
हरिहर पुत्रायप्प स्वामी देवता सुप्रियता सुप्रसन्ना वरदा भवतु सर्वं श्री मणिकंठ स्वामी देवताभ्य पादचरण राम साम ఒక్కసారి రామ్ देवतेन समेत सुब्रह्मण्य स्वामी नमः चतुर्थात्मने नमः पंचभूतात्मने नमः मध्ये मध्ये उदकपाणिं समर्पयामि पूर्वापूर्वं समर्पयामि उत्तरापूर्वं समर्पयामि हस्तं प्रक्षालयामि मुखं प्रक्षालयामि पादौ प्रक्षालयामि करोमण्डलाते चन्द्रं समर्पयामि मङ्गलमहानेकादीपं हिरण्यपात्रं नवोनन्दराजद्रव्योदानीते एकदा ब्रह्मणोपादेव यजमानाश्रेयो ददाति नीराजनानन्देन शुद्धाचमनीं समर्पयामि नेत्रे सुरक्षां धारयामि नमस्कारं करोमि भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्य प्रचोदयात् नमः नालादिवरजस्वरूपाशाय चतुर्मुखभुवनात्य चतुरूपाय हरत्राय नमः ऐरानिवरजस्वरूपाशाय पंचब्रह्मस्वरूपाय हरत्राय नमः आरानिवरजस्वरूपाशाय षण्मुखस्वरूपाय हरत्राय नमः एडानिवरज सप्तमस्वरूपाशायाः हर्षमेव एकानिवरजस्वरूपाशाय हरत्राय नमः एकादशाः ओमदानिवरजस्वरूपाशाय नवग्रहस्वरूप पन्नोन्नवेकाशोपाशाय एकादशस्वरूपाय हरत्राय नमः पन्नेण्डानिवरजस्वरूपाशाय द्वादशायस्वरूपाय हरत्राय नमः त्रयोदशोपाशाय त्रयोदशभुवनादित्यस्वरूपाय हरत्राय नमः पन्नालानिवरजपञ्चाय मोक्षदाय हरत्राय नमः स्वरूपाय श्री पूर्णपुष्कराम्बा समेत हरिहर पुत्राय स्वामी देवता पूर्वः नानाविध शुद्धोरकेन स्नापयामि हरिप्रकाशूर्णं पशुं पुष्पम् अद्यन्तान्तनामिते कामना कामं बला हरिप्रेम दादेव गृहाण परमेश्वर परमेश्वर मुखविजयवरं समर्पयामि सर्वद्रव्याणि परिकल्पयामि पूजामे शरणमय्यप्प मकरज्योतिये शरणमय्यप्प बुद्धिविश्वजातवेदो भक्तिं बुद्धिविश्वजातवेदो भक्तिं निर्ममः अशोकुष्यमय्यमापदेवनन्तरिषोदश योनिव ब्रह्मरूपेण दशतु निलुवै मणिकण्ठाय मातु ओम आपो इष्टामयो भुवः स्थानबोधेन्द्राक्षते यो विष्णुतमोदः तस्य भाजे देहनः उदरीरिं मातरः तस्मादरङ्गमावो यस्य क्षयाय नवदापो जनयता जनः शुद्धोदकेन स्नपयामि श्रीमन्महामणिकण्ठाय नमः शुद्धोदकेन स्नपयामि ओके राइट आ వెండి గిన్నె ఏమో తీసుకుంటా అంటే కదా వెండి తీసంబు అడుంది రామ్ పాడి కింద గురుతమస్తే అసురవనే బాహుభ్యావతే నమః యాతై శివతమా శివం బభూవతే నమో శివాశరవ్యాయాతరుదయానో రుద్రమణయ యాతే రుద్రశివానరఘోరా పాపగాశినే తయానస్తనువా చంద్రమయ గిరిచంద్రాభిజాకషే యామి గిరిచంద్రహస్తే వివర్షస్తవే शिवांगेन्द्रदान कुरुमाहिंसे पुरुषं जगतो शिवेन वत्साद्वाग्निशाश्चावधामसे निधानस्सर्वमिज्जगतु यश्मगुं सुमनासरो अज्जपो चतुर्विभक्ता प्रथमो दैव्यो विशगो अहीरुष्ट सर्वां जम्बयं सर्वाश्च यासुषो वैशाखुम्भेरवीमहे असंयो सर्पतिनीरग्रेवो विलोहितः तैनं गोपालुषन्तोषन्तुधार्यः तैनं विश्वाभूतानि सदृशो प्रयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय वीरुषे अथो ये अस्य तत्त्वान्नो हन्तेभ्यो गरन्नः आसीने विश्वयाने विश्वो नमो नमो सोभ्यो विश्वो नमो नमो तिष्ठभ्यो धामद्विश्वो नमो नमः सभाभ्यः सभापतिभ्यश्वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्वो नमो नमः नमः आभ्यादिनेभ्यो विविद्यन्ते विश्वो नमो नमो गणाभ्यश्वो हतेभ्यश्वो नमो नमो वृक्षेभ्यो वृक्षपतिभ्यश्वो नमो नमो व्रातेभ्यो मणिकण्ठाय नमः व्रातेभ्यो व्रातपतिभ्यश्चवो नमस्तेभ्यः रथपतिभ्यश्चवो नमो नमः सेनाभ्यः सेनानिभ्यश्च
वो नमो नमः शत्रुभ्यः संगहितृभ्यश्च वो नमो नमो लक्षभ्योर्दकारेभ्यश्च वो नमो नमः पुराणेभ्यः कर्मारेभ्यश्च वो नमो नमो बुद्धिष्ठेभ्यो निषादेभ्यश्च वो नमो नमो इष्टुभ्यो दर्पकृभ्यश्च वो नमो नमो मृगयुभ्यश्च निभ्यश्च वो नमो नमः शभ्यश्च पतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पश्वतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः प्रवक्तिने च वृत्तकेशाय च नमः सहस्राक्षाय च शततन्वने च नमो गिरिशाय च शिवविष्टाय च नमो मीविष्टमाय चेषुमते च नमो विश्वाय च वामनाय च नमो च हेन्याय च नमः सिगच्चाय च प्रभाष्याय च नमः हिरण्याय च प्रपच्छाय च नमः किगुंशिलाय च क्षयणाय च कपत्तिने च पुरस्तये च नमो गोष्ठ्याय च कुश्याय च नमः कल्प्याय च केक्याय च नमः घाट्याय च गोहरेशाय च नमो उदय्याय च निवेशाय च नमः पाग्नस्वप्याय च दर्शाय च नमः शुष्क्याय च हरिच्याय च नमो लोप्याय च लोप्याय च नमो उर्म्याय च सुर्म्याय च नमो पर्णाय च पर्णहित्याय च नमो भगवानाय च विघ्नते च नमः खिलते च प्रखिलते च नमो वक्किलिकेभ्यो देवानागुंहृदयेभ्यो नमो विच्छिन्नकेभ्यो नमो विचन्वन्तेभ्यो नमः निर्हतेभ्यो नमामि वक्तेभ्यः द्रापेन्द्र सरस्वते दरिद्रशीललोहिताः येषां पुरुषाणां येषां पशूनां माधेर्वारोपो येषां किञ्चिनामृतो याते रुद्रस्य वा तमो शिवा विश्वादेशये शिवा विश्वस्य देशये दयानो मृजीवते इमागं रुद्राय नमसे कमर्पिणे क्षेत्वीराय च वरामहे गतिम् यथांशं चतुष्पदे चतुष्पदे विश्वं पुष्पं ग्रामे अस्मिन् अनातुरं रुडानो रुद्रो गतो वेषु विक्षेत्वीराय नमसा विधेमते मानोपदीपितरं मोहमातरं प्रियामानस्तनवो रुद्रदीर्षः मानस्तोकेतरे मान आयुषिमानो गोजुमानो अश्वेशदीर्षः वीरात्मानो रुद्रवामितो भद्रविश्वन्तो नमसा विधेमते आरांते गोग्नपुरुषग्नेशयद्वीराय नमस्मे ते अस्तु रक्षातनो च देव पृष्यदा नमः शर्म यच्छद्विबर्हाः सुते सदङ्गर्तसदं युवानं मृगन्नवीमुद्रमुद्रं मृडाचरित्रे रुद्रस्वभावो अन्यन्ते अस्मिन्निव पन्तु सेनाः हरिणो रुद्रस्य हेतर्वृणक्तु परिशेषस्य दुर्मदरघायोः अवस्थिरामगमन्तमीडवस्तोकायतनयाय मृडया ोये नग्रादिभूम्या देशाकुंसास्तयोजने वधन्वान् धर्मसे नमोरुद्रेभ्यो ये पृथिव्यां ये तदिक्षेदिवे भवानुकमिव वन्दनामृत्योर्मुषीयमामृतात् यो रुद्रोऽग्नो योऽस्य भोषतीशियो रुद्रो विश्वाभुवनाभवे तस्मै रुद्राय नमोऽस्तु एते सहस्रमेकं पाशाक्षो मर्चाय हन्तवे तान् निघ्नस्य मायामि सर्वान् विजामहे चवे स्वाहा प्राणानां ग्रन्थिरसरुद्रो माविदलकल्पले शक्करि प्राणानां ग्रन्थिरसरुद्रो माविशान्तकः प्राणानां ग्रन्थिरसरुद्रो माविशान्तकः हेनान्नेनाप्यायस्वरमोद्राय विष्टवे मृत्युर्मे पाहि मृत्युर्नश्यतो आयुर्वर्धता జ్యూస్లా పంచామృతం అయిన తర్వాత జ్యూసులు వేస్తామంటే అదంతా నీళ్ళగా వచ్చేస్తుంది కొబ్బరి నీళ్ళు శ్రీర్మే భజతు अलक्ष्मीर्मे नश्यतो मनसः काममारोदं वाचस्तस्य महीमहे पशूनां रूपमन्नस्य महिश्रेष्ठेरामिषा कर्दमेन प्रजा भूता मयि सम्भव कर्दमा शत्रुपनिनुदित्यात् वये श्रियं चन्द्रां प्रभासां यशसादुरन्तीं श्रियं लोके देवदुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तमसो विजातो मनसितवसो वृक्षोऽविद्वः शुक्तिपासामलान्येष्ठ मलक्ष्मीर्नाशयाम्यहं नमस्मात् तस्मात् शिवं मेस्य अतः शान्तिं प्रयश्च मे अलोदकेन स्नपयामि अग्रादोषनाशनेऽपि तस्मात् विराधायत विरागोरिपूजः विरागोश्चरिष्यः यत्पूर्वं
पुरुषेण हविषा देवायज्ञमतन्वत वसन्तो अस्या सीदार्थं Just open చేశాను देवायज्ञं सर्वानाम् अबद्धं प्रोक्षन्नो पुरुषं जातः तेन देवाय जन्म साध्याशेषे तस्मात् सर्वोकः सस्याजग्निरे छन्दागुंसिजग्निरे तस्मात् विदुत्तस्मादावयः तस्मादश्वाजायन्त एकेतो वयात्रः गावो जग्निरे तस्माज्जातायावयः कल्पयन् मुखं किमस्य कौ बाहु बाहुच्छेदे ब्राह्मणोऽस्य मुखमासीत् बाहुः तदस्य यद्वैश्यः अध्यामंशोर्गोढायत चन्द्रमासो जातः चक्षुः सूर्यो रथायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्यादासीदन्तरिक्षं श्रीष्णोच्छौ समवर्तत पद्भ्यां भूमिर्दिशस्तोत्रात् कल्पयन् वेदाहमेतं पुरुषं महन्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि सिद्धनीरः नामानि पुष्पाण्डुकधन्यरास्ते दातारस्ताद्यमुदाजहारां वक्षप्रविद्वान् वैतस्सहस्रा तमेवं विद्वान् तैः पन्था अजनाय विद्यते यज्ञेन यज्ञमैनं तदेवाः तानि धर्माणि प्रथमानि न्यासन देहनाकं महिमानश्च जन्ते यत्र पूर्वे साध्या सन्ति देवाः अभ्यसम्भूतं पृथिव्यैर्साश्च विश्वकर्मणः समवर्तताभिः तस्य त्वष्टाविदरूपमेते तत्पुरुषस्य विश्वमाजामग्रे वेदाहमेतं पुरुषं महन्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमुतैः होते नान्यपन्था विद्यते यनाय प्रजापतिश्चरति गर्भेऽन्तः अजायमानो बहुधा विजायते तस्य वीराः परिजानन्ति योनिं मरीचीनां परमिच्छन्तु वेदसः यो देवेभ्यो आत्मते यो देवानां पुरोहितः दूसुलु चाय ब्राह्मणे रुचं ब्राह्म्यं जनयन्तः देवाग्रे तदब्रवन्यस्यैवं ब्राह्मणो विद्यात् तस्य देवा सन्वसे श्रीच्छते लक्ष्मीजपत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनो व्याप्तम् इष्टं मनिषाणाम् अमुं मनिषाणां सर्वं मनिषाणां तत्संयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतयेः दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगारुभेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदेः ॐ शान्तिः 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 आवाय सपरिवार देवताभ्यो नमः फलं मनोरथफलं पुत्रपौत्रप्रवर्धनं यस्मात् तस्मात् शिवं यस्य तशान्तिं प्रयश्च मे फलोदकेन स्नपयामि रोहित स्वामी కూడా పోయి రోహిత్ స్వామి పోయి फलं मनोरथफलं पुत्रपौत्रप्रवर्धनं फलोदकस्नानान्तरेणावाय सपरिवारदेवताभ्यो नमः हिरण्यगर्भगर्भस्थं मेम बीजं विभावसोः अनन्तपुण्यफलदं मतः शान्तिं प्रयश्च मे इक्षुकण्डरसाभिषेकं परिकल्पयामि
या फलिनेर्या फला पुष्पाया च पुष्पिणे बृहस्पति प्रसूदास्तानो चन्द्रगुणसः फलं मनोदनं पुत्रपौत्रप्रवर्धनं यस्मात् तस्मात् शिवमेस्याः अतश्शान्तिं प्रयश्च मे फलोदकेन स्नपयामि या फलिनेर्या इति फलोदकेन स्नपयामि డబ్బా తీసుకోకండి అందులో ఉండదు సామి ఇట్లా ఏ సామి నేను చెప్తాను నీకేమైతుంది మళ్ళీ గంధం పసుపు మనకు ఉంటాయి కదా అయినాక మళ్ళీ మొత్తం కడుగుదాం ఇప్పుడు బట్టి ఈ పంచామృతాలు అవి పండ్లు అవి పోయేటట్టు చూస్తాం ప్రపంచామి సత్యోజాతాయ వై నమో నమః భవే భవేనాది భవే భవస్వమాన్ భవోద్భవాయ నమః వామదేవాయ నమో జ్యేష్ఠాయ నమః శ్రేష్ఠాయ నమో రుద్రాయ నమః కాలాయ నమః కలువకర్ణాయ నమో బలవికర్ణాయ నమో బలాయ నమో బలప్రమథనాయ నమః సర్వభూతదమనాయ నమో మసన్మనాయ నమః ఘోరేభ్యో రఘోరేభ్యో ఘోరఘోరధరేభ్యః సర్వేభ్యः సర్వశర్వేభ్యో నమః అస్తు రుద్రరూపేభ్యः శ్రీమన్మహా హరిహరపుత్రాయ్యప్ప స్వామి దేవతాభ్యో నమః ఇది భస్మోదకేన స్నపయామి శుద్ధోదకం నిక్షిప్య ఎంత వచ్చినా తక్కువనే అది విగ్రహం దర్శింది లెక్క గంధం పరికల్పయామి గంధం పట్టుబెట్టు స్వామి గంధం పరికల్పయామి కుంకుమ విలేపనం పరికల్పయామి నీటిలో కప్పిటనేసి పోయి ఈశ్వరీం సర్వభూతానాం స్వామి గోపవహే శ్రీకంఠం చంద్రనం దివ్యం గంధాఢ్యం సుమనోహరం విలేపనం సురశ్రేష్ఠ ప్రీత్యర్థం మణికంఠాయ నమః గంధోదకేన స్నపయామి గంధద్వారాందురాదర్శాం చ పుష్టాంకరేషణీం ఈశ్వరీం సర్వభూతానాం స్వామిహోపవహే శ్రియం इति गन्धोदकेन स्नपयामि गन्धोदकस्नानान्तरेण शुद्धोदकं निक्षिप्य नीडु पोषणांक शुद्धोदकं निक्षिप्य चुक्क गन्धं परिकल्पयामि कुंकुम विलेपनं परिकल्पयामि पुष्पै पूजयामि अनया कृतगन्धाभिषेक पूजनेन भगवान् सर्वात्कासरं श्री हरिहरपुत्र अय्यप्प स्वामी देवता सुप्रियता सुप्रसन्ना वरदा भवतु गन्धमलङ्कृत्य गन्धाभिषेक पूजनेन भगवान् सर्वात्कासरं श्री हरिहरपुत्र अय्यप्प स्वामी देवता सुप्रियता सुप्रसन्ना वरदा भवतु चिता देव गृहाण हरिहरपुत्र अय्यप्प स्वामी देवताभ्यो नमः कुंकुमोदकेन निक्षिप्य कुंकुमं काञ्चना दिव्यं कामना कामसंभव कुंकुमेन चिता देव गृहाण मणिकण्ठाय नमः कुंकुमोदकं निक्षिप्य कुंकुमं काञ्चना दिव्यं कामना कामसंभव कुंकुमेनार्चिता देवगृहाण मणिकण्ठाय नमः कुंकुमोदकं निक्षिप्य या फलिनेर्या इति फलं तत्त्वगुम्मसः फलोदकेन स्नपयामि फलोदकस्नानान्तरेण पुनरपि शुद्धोदकेन स्नपयामि परिकल्पयामि नमस्करोमि अनया गुदा कुंकुमाभिषेकपूजनेन भगवान् सर्वात्कासरं श्री हरिहरपुत्र अय्यप्प स्वामी देवता सुप्रियता सुप्रसन्ना वरदा
भवतु। पंचामृताभिषेकपूजनेन भगवान् सर्वात्कासरं श्रेः हरिहरपुत्रायप्प स्वामी देवता वेदा पुष्पवान् प्रजावान् पशुमान् भवते चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति पुष्पोदकेन स्नापयामि। पुष्पोदके स्नानान्तरेण श्रीमन्महाहरिहरपुत्रायप्प स्वामी देवता सुप्रियता सुप्रसन्ना वरदा भवतु। सर्वं श्रीमणिकण्ठार्पणमस्तु। हिरण्यगर्भगर्भस्थमेव बीजं विभावसो अनन्तपुण्यफलदं मतः शान्तिं प्रयश्च मे। श्रीमन्महाहरिहरपुत्रायप्प स्वामी देवता सम्पूर्णानुग्रह प्रसादसिद्धिद्वारा मणिकण्ठस्वामी देवता सम्पूर्णानुग्रह प्रसादसिद्धिरस्तु तथास्तु। हरिहरपुत्रायस्तु तथास्तु। हिरण्यगर्भगर्भस्थमेव बीजं विभावसो अनन्तपुण्यफलदं मतः शान्तिं प्रयश्च मे। इति गन्धं परिकल्पयामि चुकनीडु वै मल्ल आपो विशोरकेन स्नापयामि शुद्धोरस्नानान्तरेण गन्धं परिकल्पयामि कुङ्कुमविलेपनं परिकल्पयामि परिमళद्रव्याणि समर्पयामि पुष्पं परिकल्पयामि नमस्करोमि अनयागत पुष्प उदकपूजनेन भगवान् सर्वात्कासरं श्री हरिहरपुत्रायप्प स्वामी देवता सुप्रियता सुप्रसन्ना वरदा भवतु। उत्तरचण्डीश्वराय नमः। मणिकण्ठ निर्माल्यं विसृजेत् अपवित्र पवित्रो वा सर्वावस्थाङ्गतोऽपि वा यस्मरेत् पुण्डरीकाक्षं सभाभ्य अन्तरशुचिः। पुण्डरीकाक्ष पुण्डरीकाक्ष पुण्डरीकाक्षाय नमः। सर्वाणि स्थलानि शरीराणि शुचीनि भवन्तु। इदొకసారి అంతా ఇల్లంతా చల్లేసుకోండి శుచి అంద్రత్వాద్ महेरणार्घदेयोपतमोरसः तस्य भादे देहनः उष्टेरो मातरा तस्मात् रङ्गमामवो यस्य क्षयाय चिन्वधाः आपो जनयथा जनः। వాటర్ ఉన్నాయి సార్ కింద సరిపోయినాయి అంటే పడి స్వామివారి వెంట నుంచి పడిముట్టియాం కదా స్వామివారి ముందే పడిముట్టియాలి పడికింది పెట్టి इदं परमं पवित्रं प्रजापतेयः सहयं पुरस्तात् आयुष्यमग्र्यं प्रतिमुञ्च शुभ्रं यज्ञोपवीतं फलमस्तु ते योपां पुष्पं देवान् प्रजावान् पशुमान् भवति। मणिकण्ठाय नमः। शास्त्रे नमः। पादौ पूजयामि अक्षतरु फस्ट अंगपूजयनाक अष्टोत्तराలు స్వామి తర్వాత అష్టోత్తరాలప్పుడు తులసి పెడు
त्रिनेत्राय महानास्कां पूजयामि धनागाय नमः जुगं पूजयामि ओंकार स्वरूपाय नमः अष्टौ पूजयामि सर्वेश्वराय नमः सर्वाण्यंगानि पूजयामि అది ఇదిగిన అసలు ఏ వరం వాడదు ओम नैवेद्यम महाशास्त्रे नमः महादेवाय नमः महादेवस्वाय नमः ओम प्रियाय नमः ओम लोकस्ते नमः ओम लोकवस्ते नमः ओम लोकहस्ते नमः परात्पराय नमः ओम त्रिलोकरक्षकाय नमः ओम धर्मणे नमः ओम तपस्विने नमः ओम भूतसैनिकाय नमः मंत्रवेदने नमः महावेदने नमः मार्ताय नमः जगदीश्वराय नमः लोकाध्यक्षाय नमः अग्रण्ये नमः देवते नमः अप्रमेय पराक्रमाय नमः मारुडाय नमः गज नमः इक्षन्वे नमः पुष्पवाणाय नमः महारूपाय नमः महाप्रभवे नमः मायादेवसाय नमः मान्याय नमः महानीताय नमः महागुणाय नमः महाशैवाय नमः महारुद्राय नमः वैष्णवाय नमः ओम विष्णुपूजिताय नमः ओम विघ्नेशाय नमः ओम वीरभद्रेशाय नमः ओम भैरवाय नमः ओम षण्मुखध्रुवाय नमः मेरुशृंगसमासीनाय नमः ओम संगतिविषयेताय नमः ओम देवाय नमः ओम भद्राय नमः ओम जगन्नाथाय नमः ओम गणनाथाय नमः ओम गणेश्वराय नमः महायोगिने नमः महामायिने नमः महाज्ञाने नमः महास्थिराय नमः देवशास्त्रे नमः भूतशास्त्रे नमः भीमसहाय परम नागेशाय नमः विद्यावृक्षाय नमः विभूधाय नमः व्योमकेशाय नमः सनातनाय नमः सुगुणाय नमः निर्गुणाय नमः नित्याय नमः नित्यताय नमः निराशयाय नमः लोकाशयाय नमः गणाधिकाय नमः चित्तकराधिकाय नमः व्यर्थारूपिणे नमः मलकालपञ्चाय नमः त्रिमूर्तये नमः दैत्यमदनाय नमः प्रकृत्ये नमः पुरुषोत्तमाय नमः कालज्ञाने नमः महाज्ञाने नमः कामदाय नमः कमलेक्षणाय नमः कल्पवृक्षाय नमः महावृक्षाय नमः संसारविच्छित्ते नमः पशुलोकभयङ्कराय नमः रोगहन्त्रे नमः प्राणदात्रे नमः परगर्भविभञ्जनाय नमः सर्वशास्त्रज्ञानाय नमः नीतिपते नमः भावभञ्जनाय नमः पुष्करापूर्णसंयुक्ताय नमः परमात्मने नमः स्थांगते नमः आनन्दात्मकाशाय नमः सुब्रह्मण्याय नमः बलने नमः भक्तानुकंपिते नमः देवेशाय नमः समस्त जगदाधाराय नमः सर्वाभीष्टप्रदायिने नमः शक्तियुक्तप्राप्ताय नमः सर्वांगसुन्दराय नमः श्रीं नमः हरिहरपुत्रायप्पस्वामिदेवताभ्यो नमः नानाविधपरिमलपत्रपुष्पाणि परिकल्पयामि मल्लिकादशगन्धेन मानिचार्विने प्रभो मया गुतानि पूजार्थं पुष्पाणि प्रतिपुष्यतां साक्षां प्रवृत्तिसंयुक्तं वर्णनां ज्योतिषं मया दीपं गृहाण देवेशात् घोरादिव्यज्योतिर्नमोस्तेत या फलिनेर्या फलापुष्पा या च पुष्पिणे बृहस्पतिप्रसूतास्तानो मुञ्चत्वगुम्मसः फलं मनोरथफलं पुत्रपौत्रप्रवर्धनमिस्मात् तस्मात् शिवं मेस्य अतः शान्तिं प्रयश्च मे पुष्पं परिकल्पयामि पुष्पस्योपरि या फलिनेर्या इति फलं మంచి వెనక లోపల బ్యాలెన్స్ చూడండి స్వామి ఒకసారి దేవుడి దగ్గరకు పోయేసి आवाज श्री नमः आवाज सपरिवार देवताभ्यो नमः यजमानस्य संकल्पित कार्य सिद्धि सुभारस्ति भवन्तो महन्तो न गुणन्तो तदास्तु अत्यंत अनुकूल योग्यता फलसिद्धि ఆయన కనిస్తాను అటకొలి టొక్కొలి పట్టు ఇక్కడే వచ్చరా ఇప్పుడే వచ్చరా ఓ దేవా ఓయ్ మా దేవా మా కోసమే వచ్చినావా దేవుడొచ్చినాడు చూడరు చూడరా అయ్యప్ప స్వామివారిది అటు ముఖం ఇద్దరు పట్టుకుంటారు అట్లా కాదు రైట్ ఓకే రైట్ మాయుష్యమారోగ్యం రక్షన్ ధాన్యం ధనం మొత్తం అక్కడనే సామానం సెట్ అవుతుందా చూడు లేకుంటే సామానం పెట్టేసి స్వామివారు దీపాలు చూసుకోండి స్వామి అయ్యప్ప దీపాలు చూసుకొని ఫోటో కనబడదు ஒன்னாம் திருப்படி தயக்கனவே
ரெண்டாம் திருப்படி தயட்டனவே மூணாம் திருப்படி நாலாம் திருப்படி ஐந்தாம் திருப்படி தயட்டனவே விபூதநாத பம்பை வாசனையா பாப சமாரணயா ஆறாம் திருப்படி தயட்டனவே ஏழாம் திருப்படி தயட்டனவே எட்டாம் திருப்படி ஒன்பதாம் திருப்படி பத்தாம் திருப்படி தயட்டனவே தேவா சரணம் ஸ்ரீஷபரீஷ நாதா சரணம் ஸ்ரீபூதநாத பம்பை வாசனயா பாப சமாரணயா பதினொன்றாம் திருப்படி தயகணவே பன்னிரண்டாம் திருப்படி தயகணவே பதிமூன்றாம் திருப்படி பதினாலாம் திருப்படி பதினஞ்சாம் திருப்படி தயகணவே தேவா சரணம் ஸ்ரீஷபரீஷ நாதா சரணம் ஸ்ரீபூதநாத பம்பை வாசனயா பாப சமாரணயா பரியாம் திருப்படி தயகணவே பரியாம் திருப்படி தயகணவே பத்தாம் திருப்படி பன்னாம் திருப்படி பதினெட்டாம் படி தயகணவே தேவா பாப சமாரணயா స్వామి శరణం చూడండి పూలు వేయి పూలు తీసుకొని వేయి పుష్పాన్ పరికల్పయామి ప్రార్థనా పూర్వ నమస్కారాన్ సమర్పయామి నమస్కరోమి స్వామి అక్కడ వెనక ఒకసారి స్వామి అక్కడ వెనక బట్ట దగ్గర ఒకసారి చూడండి బట్ట ఇక్కడ నీడు బండి ఇక్కడ మైక్ తీసుకుంటా శంకరాయ శాశ్వతాయ మంగళం గురువరాయ మంగళం దత్తాత్రేయ మంగళం రాజరామ మంగళం రామకృష్ణ మంగళం అయ్యప్ప మంగళం మణికంఠ మంగళం శబరీష మంగళం శాస్త్రాయ మంగళం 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 నిత్యజయ మంగళం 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 నిత్యశుభ మంగళం శంకరాయ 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 మంగళం శాంకరీ మనోహరాయ శాశ్వతాయ మంగళం శాంకరీ మనోహరాయ శాశ్వతాయ మంగళం ఆనందకర్పూర మంగళం నీరాజనదీపం సంతర్జయామి నీరాజనానంద్రేణ నేత్రేషు రక్షాన్ ధారయామి నమస్కరోమి ఓం అతమంత్ర పుష్పం ఓం యజ్ఞేన యజ్ఞమైనంత దేవాః తాని ధర్మాని పదమాభ్యాసన దేహనాకం మహిమానస్య జంతే పేశిష్టో గోవిగీతో మంత్ర పరివేష్టే విశ్వే దేవా సభాస్సదైతి అథైనం విష్ణవే చరణ్ నిర్వపదయే యజ్ఞోపై విష్ణుః యజ్ఞ ఏవాంతద ప్రతిష్ఠతే సోదోతి విష్ణవే స్వాహా యజ్ఞాయ స్వాహా प्रतिष्ठायै स्वायेति नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् महादेवी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारी धीमहि च धीमहि तन्नो वाणी प्रचोदयात् एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो रुद्र प्रचोदयात् तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नो षण्मुख प्रचोदयात् भूतनाथाय विद्महे बहुपुत्राय धीमहि तन्नो शास्त्र प्रचोदयात् ईशान सर्वविद्यानां ईश्वर सर्वभूतानां ब्रह्माधिपति ब्रह्मणोधिपति ब्रह्मा शिवो मे अस्तु सदा शिवो इति सुवर्ण वेदोक्त मंत्र पुष्पांजलिं समर्पयामि पडमेట్ల నుంచి గణపతి సుబ్రహ్మణ్యం అయ్యప్ప మీద పూలు అక్షంతలు వేయి వేదోक्त మంత్ర పుష్పాంజలిం సమర్పయామి నమస్కరోమి లోకవీర विश्ववन्द्यं विष्णुशम्भो प्रियं सुतं शिवप्रसादनिरतं शास्तारं प्रणमाम्यं यत्पूजितं मया देव परिपूर्णं तदस्तु मे अनेन मम मंडल दीक्षा మంచిగా రావాలి ఫోటో టీవీలో రాలే